प्रशान्ताशेषविघ्नाय दर्पसर्पापसर्पणात् सत्यामृतनिधानाय स्वप्रकाशविकासिने संसारव्यतिरेकाय हृतोत्सेकाय चेतसः प्रशमामृतसेकाय विवेकाय नमो नमः। अस्तु, अत्र इदानीं नमस्ते महोदयः। नमस्ते, स्वागतम्। अस्माभिः 49 श्लोकाः पठिताः खलु, अथवा 50तमः श्लोकः अपि पठितो वा? नास्ति महोदय, 50 49 खलु। श्रुताश्रुः कथितक्लेशः स्वस्वनोचितसंज्ञया सोवदत् सम्मुखायातां गर्दभीं जननीं निजाम्। किमिति वदति? इदानीं सः गर्दभः स्वजननीं, पुरतः आगतां स्वजननीं वदति। एषः ब्राह्मणपुत्रः, किं तस्य नाम? श्रुतनिधिः खलु। श्रुतनिधिः पिता, एतस्य नाम तेजोनिधिः। तेजोनिधिः इदानीं गर्दभम् आरुह्य, खरम् आरुह्य गच्छन् अस्ति, किन्तु तस्य खरस्य हिंसां करोति सः। सः खरः जननीं वदति, मातर्ब्राह्मणपुत्रोऽयं पश्य मामधमाशयः विदारयन् प्रतोदेन वहन्तं हन्तुमुद्यतः। हे मातः, अयं ब्राह्मणपुत्रः पश्य, अयं ब्राह्मणपुत्रः अधमाशयः मां प्रतोदेन विदारयन् हन्तुम् उद्यतः। अधमाशयः एषः। अधमाशयः आशयः इत्युक्ते अन्तरङ्गम् इत्यर्थः, अथवा भावः इत्यर्थः। अधमाशयः इत्युक्ते यस्य भावः अधमः, असमीचीनः, नीचः, तादृशः। अधमः आशयः यस्य सः अधमाशयः, तादृशः एषः ब्राह्मणपुत्रः किं कुर्वन् अस्ति? वहन्तं मां हन्तुम् उद्यतः। एतं वहन्तमपि मां हन्तुम् उद्यतः। कथं? प्रतोदेन विदारयन्। प्रतोदः इत्युक्ते तस्य हस्ते विद्यमाना यष्टिः, तस्य हस्ते विद्यमानं वेत्रं, तेन विदारयन्। विदारयन् इत्युक्ते तेन ताडयन्, तेन प्रहरन् मां हन्तुम् उद्यतः इत्युक्ते माम् अतीव पीडयति इति। किं करोमि यमेनाहं लब्धोनेन दुरात्मना अवटे पातयाम्येनं तनुं श्वभ्रे क्षिपामि वा। किं करोमि यमेनाहं लब्धोनेन दुरात्मना। अनेन दुरात्मना यमेन अहं लब्धः, अहं प्राप्तः। किं करोमि इत्युक्ते एतेन दुरात्मना, यमेन इत्युक्ते यमसदृशेन, एतेन दुरात्मना, दुर्बुद्धिना एतेन अहं प्राप्तः। इदानीम् अहं किं करोमि? एतम् अवटे पातयामि। अवटः इत्युक्ते कुत्र? तत्र गर्तः, कुत्रापि गर्ते एतं पातयामि वा, अथवा एतस्य तनुम्, एतस्य शरीरं श्वभ्रे क्षिपामि वा। श्वभ्रम् इत्युक्ते रन्ध्रं, तस्यापि अर्थः गर्तः इत्येव। तत्र एतं पातयामि वा, एतस्य शरीरं तत्र क्षिपामि वा इत्युक्ते एतं किमर्थम् अहं वहामि, एतं कुत्रापि अहं पातयामि, कुत्रापि गर्ते पातयामि, कुत्रापि कूपे पातयामि वा इति वदति। इत्यार्तराविणं पुत्रं साश्रुनेत्राथ गर्दभी तमुवाच ससन्तापं स्नेहसंक्रान्त तद्व्यथा। इति आर्तराविणं पुत्रं, पुत्रः आर्तरावी,
आर्तं रौति इति आर्तरावी। आर्तः इव रौति। तत्र पूर्वपदं यदा उपमानवाचकं भवति तदा एवं रीत्या आर्तरावी, एवमेव अश्वधावी इत्यपि शब्दः अस्ति। अश्वधावी इत्युक्ते यः अश्वः इव धावति सः अश्वधावी। यः आर्तः इव, आर्तः इत्युक्ते दीनः, यः आर्तः इव रौति, रौति इत्युक्ते शब्दं करोति, आक्रोशति, सः आर्तरावी इति। एवञ्च आर्तराविणं पुत्रम्, आर्तराविन् इति शब्दः नकारान्तशब्दः, अतः आर्तराविणं पुत्रं साश्रुनेत्रा गर्दभी वदति। साश्रुनेत्रा, अश्रुणा सहितं साश्रु, साश्रुनेत्रं यस्याः सा साश्रुनेत्रा इत्युक्ते अश्रुपूरितनेत्रा सा गर्दभी। तमुवाच ससन्तापं, सन्तापसहितं तं, सन्तापः इत्युक्ते पीडा, दुःखम्। इतः महान् शब्दः श्रूयते वा तत्र? महान् न, किञ्चित्, चिन्ता मास्तु। अत्र दशाधिकाः शुनकाः भषन्तः सन्ति अत्र बहिः। अस्तु अस्तु, चिन्ता मास्तु महोदय। तैः सह जनाः तु कोलाहलं कुर्वन्ति एव, किन्तु इदानीम् एते शुनकाः अपि भषितुम् आरब्धवन्तः, अतः किञ्चित् शब्दः अधिकः अस्ति अत्र। एवञ्च इति आर्तराविणं पुत्रं साश्रुनेत्राथ गर्दभी तमुवाच ससन्तापं, सन्तापसहितं दुःखसहितं तं स्नेहसंक्रांत तद्व्यथा। स्नेहसंक्रांत तद्व्यथा इत्युक्ते तस्य व्यथा इत्युक्ते पुत्रस्य गर्दभस्य व्यथा स्नेहरूपेण संक्रांता एतस्याम्। अतः स्नेहत्वेन संक्रांता, स्नेहरूपेण संक्रांता, स्नेहसंक्रांता, स्नेहे संक्रांता इति एवं वक्तुं शक्यते। स्नेहसंक्रांता तद्व्यथा यस्याः सा स्नेहसंक्रांत तद्व्यथा गर्दभी वदति। वहैनं दुर्मदं पुत्र सहस्वविषमां व्यथाम् अस्य नास्त्येव हृदये दारुणे करुणाकणः। एनं दुर्मदं वह, अस्तु वह एतं, कीदृशः एषः दुर्मदः। सहस्व विषमां व्यथां, विषमा इत्युक्ते तीव्रा, अतीव पीडादायिनी, तादृशीं विषमां व्यथां सहस्व, एतस्याः व्यथायाः सहनं करोतु। सहते इति क्रियापदम्, अतः सहस्व इति मध्यमपुरुषे एकवचने, लोट्लकारे मध्यमपुरुषे एकवचने। सहस्व विषमां व्यथाम् अस्य नास्त्येव हृदये दारुणे करुणाकणः। अस्य दारुणे हृदये करुणाकणः अपि नास्ति, इत्युक्ते करुणायाः कणः अपि नास्ति, किञ्चिदपि करुणा नास्ति। दारुणः इत्युक्ते क्रूरः, भयङ्करः, क्रूरः इत्यर्थः। एवञ्च अस्य क्रूरे हृदये, अस्य दारुणे हृदये करुणाकणः अपि नास्ति। रौद्रः शूद्रेण जातोऽयं ब्राह्मण्यां ब्रह्मवर्जितः परदुःखं न जानाति चण्डं चण्डालचेष्टितः। एषः रौद्रः, रौद्रः इत्युक्ते कोपेन युक्तः, क्रोधेन युक्तः। शूद्रेण जातः, एतस्य पूर्ववृत्तान्तं वदति इदानीं गर्दभी। गर्दभी एतत् सर्वं जानाति, एतस्य पिता कः इत्यादिकं सर्वं गर्दभी जानाति, अतः सा वदति एषः शूद्रेण जातः, ब्राह्मण्यां शूद्रेण जातः। एतस्य माता यद्यपि ब्राह्मणी अस्ति,
किन्तु एतस्य पिता कश्चित् शूद्रः अस्ति। ब्रह्मवर्जितः। ब्रह्मवर्जितः इत्युक्ते ब्रह्म इति शब्दस्य वेदः इत्यपि अर्थः अस्ति, किन्तु एषः तु वेदवर्जितः इति वक्तुं न शक्यते, एषः तु विद्वान् एव अस्ति। तर्हि ब्रह्मवर्जितः इत्युक्ते एतस्मिन् ब्राह्मण्यं नास्ति इति। अत्र ब्रह्मा इति शब्दस्य ब्राह्मण्यम् इत्यर्थः। एतस्मिन् एषः केवलं जन्मना ब्राह्मणः अस्ति, किन्तु वस्तुतः एतस्मिन् ब्राह्मण्यं नास्ति, अतः एषः ब्रह्मवर्जितः अस्ति। परदुःखं न जानाति चण्डं चण्डालचेष्टितः। चण्डालचेष्टितः एषः चण्डम् अपि परदुःखं न जानाति। चण्डः इत्युक्ते भीकरः, भयङ्करः इत्युक्ते भयङ्करमपि परदुःखम्, अन्येषां दुःखम् एषः न जानाति। इत्युक्ते अन्येषां दुःखम् अत्यधिकम् अस्ति चेदपि एषः तत् न जानाति। किमर्थम्? एषः चण्डालचेष्टितः। चण्डालः इव एषः चेष्टते, एषः चेष्टां करोति, एषः व्यवहरति। अतः चण्डालः इव व्यवहरन् एषः परदुःखं न जानाति। परदुःखं न जानाति चण्डं चण्डालचेष्टितः। दया दरिद्रं हृदयम् उवचः क्रकचकर्कशं योनिसङ्करजातानाम् एतत् प्रत्यक्षलक्षणम्। पुनः इदानीं वदति दया दरिद्रं हृदयम्। एतस्य हृदये दयायाः दारिद्र्यम् अस्ति इत्युक्ते एतस्य हृदये दया अल्पा एव अस्ति, अल्पा एव दया अस्ति एतस्य। अतः एतस्य हृदयं दया दरिद्रं, दयया दरिद्रं दया दरिद्रम् इति तत्र तृतीया तत्पुरुषः। दया दरिद्रं हृदयम् उवचः क्रकचकर्कशम्। क्रकचः इत्युक्ते तत्र किमुच्यते, तत्र वृक्षस्य कर्तनं कुर्वन्ति खलु, तत्र कन्नडभाषायां गरगस इति। गरगस इति कन्नडभाषायाम् अस्ति। बार्क बार्क किमिति? ट्री बार्क ऑफ द ट्री। इत्युक्ते तस्य कर्तनं येन उपकरणेन क्रियते तत्। इत्युक्ते गन्धलेपनं कुर्वन्तः, गन्धं चन्दनं कृतवन्तः। न इत्युक्ते यस्य कस्यापि वृक्षस्य कर्तनं येन उपकरणेन क्रियते तद् उपकरणं क्रकच, उपकरणस्य नाम क्रकचः इति। Axe kind of thing. Axe, okay. तस्य किमपि आङ्ग्लपदम् अहं न जानामि। सा इति वदन्ति खलु, SAW सा। किमिति? तेलुगु भाषायां रम्पं वदन्ति मन्ये। स्यात् स्यात्। सा इत्येव आङ्ग्लभाषायाम्। आम्। स एव क्रकचः इति। क्रकचः इव कर्कशं तस्य वचः इति। इत्युक्ते तावत् कर्कशं तावत् तीक्ष्णम् इत्यर्थः। पुनः योनिसङ्करजातानाम् एतत् प्रत्यक्षलक्षणम्। योनिसङ्करजातानाम् इत्युक्ते साङ्कर्यम् इत्युक्ते तत्र एकस्य माता एकवर्णीया पिता अन्यवर्णीयः इत्येवं रीत्या यत्र वर्णसङ्करः अस्ति, एवं वर्णसङ्करात् जातानाम् एतत् प्रत्यक्षलक्षणं। तादृशानां जनानाम् एतदेव प्रत्यक्षतः दृश्यमानः स्वभावः एषः एव इति। नवनीतोपमा वाणी करुणाकोमलं मनः एकबीजप्रजातानां भवत्यवनतं शिरः।
नवनीतोपमा वाणी एतत् केषां भवति एकबीजप्रजातानाम् एकबीजप्रजाताः इत्युक्ते एवं वर्णसङ्करं विना इत्युक्ते समानवर्णे एव जातः इत्युक्ते मातापि समानवर्णीय पितापि समानवर्णीयः इत्येवं तादृशः भवति एकबीजप्रजातः एवञ्च एकबीजप्रजातानां जनानां भवति अवनतं शिरः इत्युक्ते तेषां शिरः अवनतं भवति इत्युक्ते ते विनयशीलाः भवन्ति इति शिरः अवनतं भवति इत्यत्र सर्वत्रापि तस्य अर्थः ते विनयशीलाः भवन्ति इति ग्रीवास्तम्भः भवति इत्यस्य अर्थः ते अहङ्कारिणः भवन्ति इति एवञ्च एतादृशानां जनानाम् इत्युक्ते ये समानवर्णे जाताः तेषां तु शिरः अवनतं भवति तेषां वाणी नवनीतोपमा भवति नवनीतम् इव इत्युक्ते तावत् मृदु भवति इति वाणी मृद्वी भवति करुणा कोमलं मनः मनः करुणा कोमलं भवति इत्युक्ते करुणया कोमलं तत्र पूर्वं यदुक्तं तस्य साक्षात् विपरीतं पूर्वं तत्र हृदयं दयादरिद्रम् इत्युक्तं खलु अत्र तु मनः करुणा कोमलं तत्र दयया दरिद्रम् अत्र करुणया कोमलं पुनः वचः कीदृशं तस्य इत्युक्ते संकरात् जातस्य वचः कीदृशं भवति क्रकचकर्कशं क्रकचः इव कर्कशं किन्तु एतस्य नवनीतोपमा नवनीतसदृशी वाणी भवति इत्येवं तत्र भेदः दृश्यते नवनीतोपमा वाणी करुणा कोमलं मनः एकबीजप्रजातानां भवत्यवनतं शिरः अनन्तरं रटति कटुकाटोपं कोपादकारणवैरवात् वैरवान् स्पृशति न दयां दैन्यापन्ने बिजातितया शठः क्षणरसिकतालोलः सेवाश्रिता नवमन्यते गुणिषु कुरुते गर्वोद्गारान् अखर्वगलः खलः पृथ्वी इति वृत्तम् अत्र रटति कटुकाटोपं रटति कटुकाटोपः इत्युक्ते अतीव किं तीक्ष्णान् शब्दान् आटोपः इत्युक्ते अहङ्कारयुक्तं वचः अहङ्कारयुक्ताः शब्दाः आटोपः इत्यस्यैव तथा अर्थः पुनः सः आटोपः कटुः अपि इत्युक्ते तीक्ष्णः अपि एवञ्च कटुकाटोपं कटुः कटुकः इति समानं कटुः एव कटुकः एवञ्च कटुकाटोपं रटति पुनः तत्र रटति इत्यत्रापि ये पक्षिणः काकसदृशाः पक्षिणः ये भवन्ति तेषां शब्दः एव रटनम् इत्युच्यते काकः रटति इत्येवम् एतादृशाः एव प्रयोगाः क्रियन्ते अतः तादृशवचनान्यपि सः रटति इति वदति इत्यपि न रटति इति कथनेन तत् अर्थहीनम् इत्यपि भावः तेन प्राप्यते एवञ्च कटुकाटोपं रटति किमर्थं कोपात् रटति कटुकाटोपं कोपादकारणवैरवान् स्पृशति तत्र वैरवः इति शब्दस्य कः अर्थः इति अस्माभिरेव ऊहनीयं भवति इदानीं तत्र वैरम् इति एकः अर्थः एवम् ऊहितुं शक्यते किन्तु अत्र कटुकाटोपः इति उक्तमिति कारणेन किञ्चित् शब्दसम्बद्धं स्यादिति इत्यपि ऊहितुं शक्यते तथा ऊहा क्रियते चेत् विकृतः रवः
विरवः तस्य भावः वैरवम् अथवा विरवः एव वैरवः इत्येवम् अपि वक्तुं शक्यते। कोपात् अकारणवैरवान् स्पृशति इत्युक्ते वृथा आक्रोशः इति। अकारणवैरवान् अकारणवैरवान् रटति। तत्र रटति इत्यनेन सह एव अन्वयः कर्तव्यः। स्पृशति इति अग्रे। स्पृशति न दयां, दयां न स्पृशति इति तस्य अन्वयः अग्रे भवति। अतः अकारणवैरवान् इत्युक्ते कारणं विना विकृतान् स्वरान् रटति इत्यर्थः। इत्युक्ते विकृतस्वरयुक्तान् शब्दान् रटति इत्युक्ते विकृतम् आक्रोशं करोति इति तात्पर्यं वयम् अत्र चिन्तयितुं शक्नुमः। तत्र वैरवः इति शब्दः कश्चन तद्धितशब्दः इति ज्ञायते, तद्धितान्तशब्दः इति ज्ञायते। तस्य वैरम् इत्यस्य तद्धितान्तरूपं वैरवम् इति किञ्चित् कष्टं, तथा प्राप्तुं किञ्चित् कष्टं। वीरवः इति शब्दस्य किञ्चित् अनायासेन वयं वैरवः इति रूपं प्राप्तुं शक्नुमः। इत्युक्ते तत्र स्वार्थे, इत्युक्ते विरवः इत्यस्मिन् अर्थे एव कश्चन अण् इति प्रत्ययः योजितः चेत् वैरवः इति भवति। इत्युक्ते विरवः इत्येव अर्थः, इत्युक्ते विकृतः रवः इत्येव अर्थः भवति। एवमर्थः तत्र ऊहितुं शक्यः। एवञ्च वैरवान् रटति इति। अनन्तरं शत्रून् इति न भवितुमर्हति वा महोदय? किमिति? शत्रून्, शत्रून् इति, शत्रवः इति वैरिणः, तदेव वैरवः, तत्र शत्रवः, शत्रून् इति। तत्र शत्रून् इति स्वीकुर्मः चेदपि अन्वयः कथम् इति प्रश्नः पुनः। अकारणवैरवाः इत्यत्र शत्रवः इति अर्थः एकवारं मया चिन्तितः, तथा स्यात् इति, किन्तु अन्वये क्लेशः भवति तत्र। अकारणेन शत्रून् कल्पयति अथवा अकारणेन शत्रून् संयोजयति इति न, किन्तु तत्र केन क्रियापदेन सह अन्वयः इति वक्तव्यम्। स्पृशति इति अनेन एव योजयामश्चेत् तद् भवितुमर्हति इति एकः विचारः तावदेव। यतोहि तत्र अग्रे स्पृशति न दयां, दयां न स्पृशति इति तत्र तस्यापि अन्वयः वक्तव्यः भवति। तदर्थम् अन्यत् किमपि क्रियापदं तत्र द्वितीयपादे न उक्तम्। आम्, तदपि अस्ति। तदेव तत्र తెలుగు భాషాయాम् एवं वदन्ति किल, అనవసరంగా గొడవలు పెట్టుకొని శత్రువులను పెంచుకుంటున్నాడు. స్పృశతి ఇత్యర్థः तस्मिन् अर्थे अहं योजयामि, परन्तु अन्यत् क्रियावाक्यमपि स्पृशति इति क्रियापदं तत्र सन्दर्भानुसारम् आनेतुं शक्यते, किन्तु प्रकृते स्पृशति इति क्रियापदेन सह अन्वयं कुर्मः चेत् तस्य अग्रे दयां न दयां दैन्यापन्ने विजातितयाष्टः इति तत्र अन्वयं कर्तुं किमपि क्रियापदं न प्राप्यते। वैरवः इति शब्द, अत एव मया तत्र वैरवः इति शब्दस्य विरवः इत्युक्ते विकृतः रवः इत्यस्मात् शब्दात् स्वार्थे अण् प्रत्ययः कृतः चेत् वैरवः इति भवति। इत्युक्ते विरवः इत्येव अर्थः। यथा सेना एव सैन्यम् इति, यथा अनुष्टुप् एव अनुष्टुभम्
विशेषः एव वैशेषिकः इत्येवं बहुत्र स्वार्थे एते तद्धितप्रत्ययाः क्रियन्ते। अनुप्रत्ययस्य अण् प्रत्ययः, अस्तु। ठक् प्रत्ययः इत्यादयः प्रत्ययाः स्वार्थे कदाचित् क्रियन्ते। तद्वदेव अत्रापि विरवः एव वैरवः इति स्वार्थे अण् प्रत्ययः इत्येवं कुर्मः चेत् विकृतः स्वरः, विकृतः रवः इत्येव अर्थः प्राप्यते। तादृशं वैरवान् रटति इति रटति इत्यनेन सह तत्र अन्वयः कर्तुं शक्यते। अनन्तरं स्पृशति न दयां दैन्यापन्ने विजातितया शठः। दैन्यापन्ने, दैन्येन आपन्नः इत्युक्ते दीनः यः अस्ति तस्मिन् दयां न स्पृशति इत्युक्ते दयायाः स्पर्शमपि न करोति, इत्युक्ते दयां नैव दर्शयति। किमर्थं विजातितया? पुनः तत्र विजातितया इत्युक्ते संकरतया संकराद् उत्पन्नः इति कारणेन इति। विजातितया शठः, शठः इत्युक्ते धूर्तः इति। अनन्तरं क्षणरसिकतालोलः सेवाश्रितान् अवमन्यते। क्षणरसिकतायां लोलः इत्युक्ते केवलं क्षणे प्राप्यमाणः यः रसः इत्युक्ते यत् सुखं तस्मिन् सुखे लोलः भवति। सेवाश्रितान् अवमन्यते, सेवां कुर्वन्तः इत्युक्ते सेवां कुर्वन्तः एतम् आश्रित्य ये भवन्ति तान् अवमन्यते, तस्य अवमानं करोति। गुणिषु कुरुते गर्वोद्गारान् अखर्वगलः खलः। गुणिषु कुरुते गर्वोद्गारान्, गुणिषु गर्वोद्गारान् कुरुते। गर्वोद्गारः इत्युक्ते अहङ्कारयुक्तं वचनं। कुरुते केषु गुणिषु, ते गुणवन्तः चेदपि गुणवत्सु अपि एषः तत्र अहङ्कारेण युक्तानि वचनानि वदति। कीदृशः? अखर्वगलः, तस्य गलः अखर्वः भवति। अखर्वः इत्युक्ते दीर्घः इति, खर्वः इत्युक्ते ह्रस्वः इति, अखर्वः इत्युक्ते दीर्घः इति। इत्युक्ते तस्य गलः दीर्घः भवति। गलः दीर्घः इत्युक्ते तत्र अनपेक्षितं बहु भाषते इति। तस्य कण्ठः दीर्घः इत्युक्ते सः अत्यधिकं भाषते, अनपेक्षितं भाषते इति। अखर्वगलः खलः, खलः इत्युक्ते दुष्टः अस्ति खलु। खलः इति विलन् इत्यस्मिन् अर्थे खलः इति वदामः खलु। एवञ्च रटति कटुकाटोपं कोपादकारणवैरवान् स्पृशति न दयां दैन्यापन्ने विजातितया शठः। क्षणरसिकतालोलः सेवाश्रितान् अवमन्यते गुणिषु कुरुते गर्वोद्गारान् अखर्वगलः खलः। इति दुस्सहमाकर्ण्य गर्दभीवचनं द्विजः सर्वप्राणिस्वनाभिज्ञः सम्मोहाभिहतोपतत्। एतत् सर्वं तत्र गर्दभे उपविष्टवान् अस्ति खलु तेजोनिधि, सः एतत् सर्वं श्रुतवान्। गर्दभ्या उक्तम् एतत् सर्वं वचनं सः श्रुतवान्। सः सर्वप्राणिस्वनाभिज्ञः, सर्वेषामपि प्राणिनां स्वनं, स्वनम् इत्युक्ते तेषां ध्वनिः, तस्य अभिज्ञः इत्युक्ते तत् सः जानाति स्म, अवगच्छति स्म। प्राणिनां शब्दं श्रुत्वा ते किं वदन्ति इति सः अवगच्छति स्म। इत्युक्ते पश्यन्तु, तस्य ज्ञानं तु तावदस्ति, सर्वमपि जानाति सः, प्राणिनां भाषामपि जानाति। अतः गर्दभ्या यदुक्तं तदपि तेन अवगतम्। इदानीं गर्दभ्यः किमुक्तं? एषः एतत् वर्णसङ्करात् जातः इति गर्दभ्यः उक्तं खलु। तत् श्रुत्वा सः अत्यन्तं दुःखितः
सम्मोहाभिहतो अपतत्, सम्मोहेन अभिहतः इत्युक्ते मूर्छया अभिहतः अपतत् पतितवान्। सम्मोहः इत्युक्ते मूर्छा, तेन अभिहतः इत्युक्ते तेन आहतः अपतत्। सलब्धसंज्ञः सुचिरात् मेरुशृङ्गादिवच्युतः तत्याज सहसा दर्पं नष्टाखिलपुरोन्नतिः। सः लब्धसंज्ञः, संज्ञा इत्युक्ते प्रज्ञा इति, लब्धसंज्ञः इत्युक्ते लब्धा संज्ञा येन, सः लब्धसंज्ञः इत्युक्ते सः प्रज्ञां प्राप्य, तस्य प्रज्ञा आगता, इदानीं तस्य संज्ञा आगता। सुचिरात् मेरु सुचिरात्, सुचिरात् इत्युक्ते बहुकालानन्तरं, बहुकालं यावत् सः तत्र मूर्छितः एव आसीत् इत्युक्ते एतावत्पर्यन्तं तस्य कुलविषये अहङ्कारः तथा अत्यधिकः आसीत् इति कारणेन तस्य पतनमपि अतीव कष्टकरमेव भवति। एवञ्च सः लब्धसंज्ञः सुचिरात् मेरुशृङ्गादिवच्युतः, मेरुशृङ्गः इत्युक्ते तत्र अत्यन्तं उन्नतं भवति तत् मेरुशृङ्गं। तस्मादिव इत्युक्ते मेरुशृङ्गात् पतनं यथा अतीव आघातं जनयति, तद्वदेव सः आहतः, तद्वत् सः पतितवान् इति। इत्युक्ते बहुकालं यावत् सः संज्ञामेव न प्राप्तवान्। सुचिरात् संज्ञां प्राप्य तत्याज सहसा दर्पं, सहसा इत्युक्ते झटिति, अनुक्षणं, तत्क्षणं, दर्पं तत्याज, दर्पं त्यक्तवान्, त्यजति इत्यस्य लिट्लकारः तत्याज इति, दर्पं त्यक्तवान्। नष्टाखिल कुलोन्नतिः, तस्य कुलोन्नतिः इत्युक्ते तस्य कुलविषये यः अभिमानः आसीत् सः नष्टः इदानीं। सम्मूर्च्छितो विषेणेव स गत्वा मातुरन्तिकं यथा श्रुतं निवेद्यास्यै सर्वं पप्रच्छतां रहः। इदानीं सा गत्वा मातरं पृष्टवान्, सत्यं वदतु इति, किं जातम् इति। सम्मूर्च्छितो विषेणेव स गत्वा मातुरन्तिकम् इत्युक्ते विषेण सम्मूर्च्छितः इव तस्य स्थितिः आसीत्। मातुः अन्तिकं गत्वा, मातुः समीपं गत्वा यथाश्रुतम् अस्यै निवेद्य, यथाश्रुतं गर्दभिः यद्यद् उक्तवती तत् सर्वमपि मात्रे निवेद्य, मातरम् उक्त्वा सर्वं पप्रच्छतां रहः। रहः इत्युक्ते सीक्रेट्, रहस्यम् इति वदामः खलु, तदेव। यद्यत् रहस्यमस्ति तत्सर्वं पप्रच्छ इत्युक्ते किं रहस्यं, रहसि प्रवृत्तं यदस्ति तत् किम् इति सः पृष्टवान्। तनुत्यागप्रवृत्तेन पृष्टा सा तेन शापिता। न वदति चेत् अहं तनुत्यागं करोमि इत्युक्ते सुइसैड् करोमि इति वदति। तनुत्यागप्रवृत्तेन तेन सा पृष्टा, भवती न वदति चेत् अहम् आत्महत्यां करोमि इति उक्तवान्। पुनः तेन शापिता, तेन शापिता इत्युक्ते सः किमुच्यते, शपथं कृतवान्। शपथम् इति उच्यते खलु तत्र, शपते इति तत्र क्रियापदम्। शपति इत्युक्ते शापं ददाति इत्यर्थः। शपते इत्युक्ते कसं खाना इति हिंदी भाषायां वदन्ति। प्रमाणमिति वदन्ति किल। सत्यं सत्यम्। अतः तेन शापिता सा माता
इदानीम् अधोमुखी तम् अवदत् वैलक्ष्यलुलिताक्षरैः। अधोमुखी, सा अधोमुखी जाता। पुनः वैलक्ष्यलुलिताक्षरैः तम् अवदत्। वैलक्ष्येन लुलितानि अक्षराणि आसन् तस्याः। लुलितानि इत्युक्ते अस्पष्टानि। केन कारणेन? वैलक्ष्येन। वैलक्ष्यम् इत्युक्ते यद्वदति तत्र एकाग्रता नासीत्, तत्र लक्ष्यं नासीत्। विलक्षस्य भावः वैलक्ष्यम् इत्युक्ते लक्ष्याभावः। इत्युक्ते यद्वदति तत्र तस्याः लक्ष्यं नासीत्। तेन कारणेन अक्षराणि अपि लुलितानि भवन्ति स्म, इत्युक्ते अस्पष्टानि भवन्ति स्म। तादृशैः अक्षरैः सा अवदत्। लज्जाकरम् असत्कर्म कथं तत् कथयामि ते, संसारादपि साश्चर्यं गहनं स्त्रीविचेष्टितम्। एतत् सर्वम् अहं न वदन्नस्मि, क्षेमेन्द्रः वदन्नस्ति। क्षेमेन्द्रोऽपि न, तेजोनिधेः माता वदन्ती अस्ति। अतः एतत् सर्वम् अहं केवलम् एतस्य विवरणं कुर्वन् अस्मि। अत्र किं वदन्नस्ति एषः इत्युक्ते संसारादपि साश्चर्यं गहनं स्त्रीविचेष्टितम्। स्त्रीविचेष्टितम् इत्युक्ते स्त्रीणां चेष्टाः संसारादपि साश्चर्यं गहनम् इत्युक्ते एषः संसारः इत्युक्ते एषः प्रपञ्चः एव अतीव विस्मयकरः, आश्चर्यजनकः। तदपेक्षयापि साश्चर्यम् इत्युक्ते आश्चर्यसहितं, विस्मयजनकं। पुनः गहनं, गहनम् इत्युक्ते अतीव गभीरम् इत्युक्ते सम्पूर्णतया अवगन्तुम् अशक्यं भवति स्त्रीविचेष्टितम् इति। लज्जाकरम् असत्कर्म कथं तत् कथयामि ते, यत् मया कृतं तत् असत्कर्म इत्युक्ते असमीचीनं कर्म, लज्जाकरमपि इत्युक्ते लज्जाजनकं, तदहं कथं कथयामि। इत्युक्ते तदहं कथं कथयामि इत्युक्त्वा अग्रे कथयिष्यति सा, इत्युक्ते तादृशम् असत्कर्म, तादृशं लज्जाकरं तत् इति वदति। अस्तु, अद्य अहम् अधिकं दीर्घकालं यावत् अद्य वक्तुं न शक्नोमि। इदमिदानीं स्वस्थः सञ्जातः, अतः विवरणमत्र स्थगयामि। भवन्तः प्रश्नान् प्रष्टुं शक्नुवन्ति। इदानीं एतावत्पर्यन्तं यत् पठितं तत्र प्रश्नान् प्रष्टुं शक्नुवन्ति। अग्रिमश्लोकान् वयम् अग्रिमकक्षायां पश्यामः, अग्रिमसप्ताहे पश्यामः। महोदय, भवतः आरोग्यम् अस्वस्थ अस्ति चेत् अग्रे पुनः पठामः महोदय। चिन्ता नास्ति, इत्युक्ते चिन्ता नास्ति, तत्र प्रश्नान् प्रष्टुं शक्नुवन्ति। इत्युक्ते स्वयम् अहं विवरणं करोमि चेत् मया एव वक्तव्यं खलु, अतः तत्र दीर्घकालं यावत् वक्तुं किञ्चित् कष्टम्, इतोपि तत्र पूर्णतया सम्यक् न जातम्, अतः किन्तु प्रश्नान् पृच्छन्तु, चिन्ता नास्ति। महोदय, मम लघु शङ्का एव। अहं गतवारे न अशृणवम्। अथ तद् ब्राह्मणस्य दर्पयुक्तः ब्राह्मणः, तद् ब्राह्मणपुत्रः इति एव सर्वप्रथमश्लोके उक्तं किल? सत्यं सत्यं। यत् कथा, या कथा अधुना प्रचलति, सर्वप्रथमश्लोके ब्राह्मणपुत्रः एव उक्तवान्। सत्यं। अधुना तद् योनिशङ्करपुत्रः इति वदन्ति। तदानीम् इत्युक्ते आरम्भे एव यत् सीक्रेट् यदस्ति तत् रिवील् न करणीयम् इति आदौ ब्राह्मणपुत्रः इति उक्तम्। अस्तु अस्तु। इदानीं तत्र रहस्यं यदस्ति तत् रहस्यस्य प्रकाशनं क्रियते इदानीं। पूर्वमेव उक्तं चेत् स्वारस्यं न भवति, अतः पूर्वं यथा अन्ये सर्वे जानन्ति तदेव तत्र उक्तम्।
अन्ये सर्वे इति न, एषः तेजोनिधिः अपि यद् जानाति स्म, यत् चिन्तयति स्म, तदेव तत्र आरम्भे उक्तम्। मम शङ्का आसीत् अत्र तेजोनिधेः अयं या कथा चलति सा एव अन्यत् प्रचलति वा इति मम शङ्का आसीत्। अस्तु, आम् अस्तु, धन्यवादः। महोदय, गर्वोद्भारान् कर्वगलः अकर्वगलः इत्युक्ते किं महोदय? 57 श्लोकं गुणीषु कुरुते। तत्र खर्वः इत्यस्य ह्रस्वः इत्यर्थः, ह्रस्वः इति। अखर्वः इत्युक्ते दीर्घः इति। ओके। इत्युक्ते कस्यचित् गलः दीर्घः इत्युक्ते वयम् अस्माकं भाषायां जिह्वा दीर्घा इति वदामः। इत्युक्ते यः अधिकं भाषते, यः अनपेक्षितं भाषते अथवा कटुवचनानि यः वदति, तस्य जिह्वा दीर्घा इति वयं वदामः। अत्र तु गलः दीर्घः इति उक्तं तावदेव। तस्य तात्पर्यं तदेव। सः तु अन्येषां विषये अनपेक्षितभाषणं करोति, अनपेक्षितान् विषयान् वदति इत्यादि। गर्वोद्भारान् उच्चैस्वरेण वदति इति न वक्तुम् अर्हं वा महोदय? अत्र उच्चैस्वरेण अथवा कलहयुक्त तमपि अर्थं स्वीकर्तुं शक्नुमः। आमां, तमपि अर्थं स्वीकर्तुं शक्नुमः। अत्र तु तदेव अस्माभिः तात्पर्यं गृहीतव्यम्। अत्र तु अस्माकं व्याख्यानं नास्ति इति कारणेन तस्य किम् एषः एव अर्थः इति स्पष्टं वक्तुं न शक्यते। अतः गर्वभारात् तत् कलह अकर्वगलः इति। न, तत्र भारः न, गर्वोद्गारः। गर्वोद्गारः इत्युक्ते गर्वसहितः उद्गारः इति। ओके ओके। इत्युक्ते अहङ्कारेण युक्तानि वचनानि इत्यर्थः तावदेव। गर्वोद्गारः इत्युक्ते गर्वोद्गाराः इत्युक्ते अहङ्कारेण युक्तानि वचनानि। गर्वपूर्णानि वचनानि। धन्यवादः महोदय। अन्यत् किमपि? महोदय, पुनः सम्मूर्छितो विषयेणेव not here. विषयेण सम्मूर्छितः इव। विषयेण सम्मूर्छितः इत्युक्ते सम्मूर्छितः इत्युक्ते प्रज्ञाशून्यः। कथं विषयेण इत्युक्ते विषयेण सम्मूर्छितः यथा विषस्य अपगमनानन्तरं अथवा विषस्य निवारणानन्तरं यथा उत्तिष्ठति तथा संज्ञां प्राप्य सः उत्थितः। अथवा किमस्ति तत्र सम्मूर्छितो विषयेणैव स गत्वा मातुरन्तिकम्। अथवा विषयेण सम्मूर्छितः इत्युक्ते विषयेण आहतः इव। अवगतं। विषदंशेन पीडितः इव। ओके इति अर्थः अपि स्वीकर्तुं शक्यते। अत्र विषदंशेन इत्युक्ते तत्र गर्दभ्या यदुक्तं तत् विषदंशनमिव जातम् इति तस्य। विषदंशनेन या पीडा उत्पद्यते तादृशीम् एव पीडाम् अजनयत् गर्दभ्याः वचः इति
अस्तु, अन्यत् किमपि अस्ति वा? नास्ति चेत् समापयामः। महोदय। धन्यवादः महोदय। अस्तु, तर्हि शान्तिमन्त्रं धन्यवादः वदामि। महोदय। शान्तिमन्त्रं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। अस्तु, अग्रिमसप्ताहे पुनः मिलामः। धन्यवादः महोदय। धन्यवादः। धन्यवादः महोदय। शुभरात्रिः सर्वेभ्यः। धन्यवादाः। शुभरात्रिः। शुभरात्रिः।